श्रीं ईश्वर्यै नमः श्रीं शिवायै नमः श्रीं वाङ्मात्रायै नमः श्रीं महारात्र्यै नमः श्रीं कालरात्र्यै नमः श्रीं त्रिलोचनायै नमः श्रीं महाकाल्यै नमः श्रीं कपाल्यै नमः श्रीं तस्यै नमः श्रीं महागौर्यै नमः श्रीं तिलोत्तमायै नमः श्रीं काल्यै नमः श्रीं कराल्यै नमः श्रीं विक्रान्तायै नमः श्रीं कामाक्षै नमः श्रीं कामदायै नमः श्रीं शुभायै नमः श्रीं चण्डिकायै नमः श्रीं चण्डरूपायै नमः